तर्हि ह्यः अस्माकं चर्चा आसीत् यत् प्रथमहल् ग्रहणं किमर्थम् इति। सूत्रे हल् द्वयं वर्तते। तत्र आदौ एकं हल्पदम्, अन्तिमे एकं हल्पदम्। अन्तिम हल्पदस्य प्रयोजनं विभेद इत्यादौ प्रदर्शितमेव। इदानीम् आदौ यत् हल्पदं तन्नापेक्षते, इत्युक्ते तदभावेपि यत् कार्यं हल्पदेन साध्यते तदभावेपि संयोगान्तस्य लोप इत्यनेन साधयितुं शक्यते। यतोहि हल् परः यः हल् भवति तर्हि द्वयोः हलो किं भवति, संयोगः भवत्येव। एवं च संयोगान्तस्य लोपः इत्यनेनैव सिद्धे हल् ग्रहणं मास्तु इति आक्षिप्तम्। तदानीं तस्य समाधानं वक्तुम् आरब्धं, काचित् कारिका अत्र आरब्धा यत् संयोगान्तस्य लोपे कृते राजा इत्यादौ नकारस्य लोपः न स्यात् इति। तत् कथम् इति चेत् राजन् सु इत्यवस्थायाम् इदानीं यदि सोः हल्यादिति सूत्रेण लोपः नास्ति, संयोगान्तस्य इत्यनेनैव लोपः, तदानीं सोः लोपे इदानीं नकारस्य लोपार्थं यदा न लोपः प्रातिपदिकान्तस्य इति सूत्रम् आयाति तदानीं तद्दृष्ट्या संयोगान्तस्य लोपः यदि असिद्धं भवति। यदि असिद्धं भवति तर्हि इदानीं पदान्ते नकारः न दृश्येत। तस्मात् न लोपः प्रातिपदिकान्तस्य इत्यनेन न लोपः न स्यात्। किञ्च रात्तु रेफात् परस्य तकारस्यापि अविभः इत्यादि प्रयोग अग्रे पुनः चर्चा अस्ति एव। अविभः इत्यत्रापि अविभर् प्लस्त इत्यवस्थायां रेफात् परस्य तकारस्यापि संयोगान्तस्य लोपः इत्यनेन लोपं कर्तुं न शक्यते। यतोहि रात्सस्य इति नियमः, रेफात् परस्य सस्येव लोपो भवति इति कथनात् तत्र रेफात् परस्य तकारस्य लोपो भवितुं नार्हति इति अपरा काचित् आपत्ति प्रदर्शिता। किञ्चित् विस्तरेण पश्यामः। ह्यः एतावता चर्चा सञ्जाता। तथा हि सखा इत्यत्र न लोपो न स्यात्। संयोगान्तस्य लोपः इति कल्पनेन सखा इत्यत्र न लोपो न स्यात्। संयोगान्तलोपस्य असिद्धत्वात्। संयोगान्तलोपस्य असिद्धत्वात्। इदानीं तत् समर्थयितुं किञ्चित् आरभ्यते यत् संयोगान्तस्य लोपेनैव भवति इति। तत् समर्थयितुं संयोगान्तस्य लोपस्य असिद्धत्वात् खलु न लोपः न स्यात् इति उच्यते। वस्तुतः संयोगान्तलोप असिद्धो न भवति इति इदानीं ज्ञापयते। कथम् इति चेत् अयं पूर्वपक्षः एव, सिद्धान्तः नास्ति। संयोगान्तलोप असिद्धः भवति तस्मात् न लोपः न स्यात् इति खलु आक्षेपः। वस्तुतः संयोगान्तलोपः असिद्धः न भवति। कथम् इति चेत् संयोगान्तलोपो न सिद्धः नङि समुद्ध्यो इति सूत्रे सम्मुतिग्रहणात् ज्ञापकात्। नङि समुद्ध्योः इत्यत्र सम्मुतिग्रहणं वर्तते। तत्र सम्मुतिग्रहणं किमर्थमस्ति? यत् सम्बुद्धौ नकारस्य लोपो न स्यात्। राजन् इत्यवस्थायां सोः लोपे कृते इदानीं नान्तं पदं जातं खलु संबोधने। नान्तं पदं जातं, नान्तं जातं चेत् किं स्यात्? न लोपः प्रातिपदिकान्तस्य इत्यनेन न लोपापत्तिः स्यात्। तन्माभूत् इत्येतदर्थं सूत्रमारब्धं नङि सम्बुद्ध्योः, अर्थात् संबोधने नकारस्य लोपो न भवति इति आरब्धम्। वस्तुतः इदानीम् अत्र सम्बुद्धिग्रहणं नापेक्षते। किमर्थं नापेक्षते? किमुक्तं भवद्भिः? इदानीं संयोगान्तस्य लोपे कृते संयोगान्तलोपः असिद्धः भवति। एवं च सम्बोधनावस्थायामपि हल् इति पदं मास्तु, संयोगान्तस्य लोपः इत्यनेनैव लोपं कुर्वन्तु। इदानीं लोपे कृतेपि संबोधनसुविभक्तेः लोपे कृतेपि इदानीं संयोगान्तस्य न लोपदृष्ट्या संयोगान्तलोपस्य यदि असिद्धता प्रतिपाद्यते तदानीं राजन् इत्यत्रापि असिद्धः एव संबोधने। यदि असिद्धः तदानीं नकार लोपापत्तिः न स्यात्। न लोपं वारयितुं खलु नङि समुद्ध्यो इति सूत्रम् आरब्धं। संबोधने न लोपः न भवति इति, तदर्थं नङि समुद्ध्यो इत्यत्र सम्बुद्धिग्रहणं कृतम्। इदानीं यदि संयोगान्तस्य लोपः इत्यस्य असिद्धता ज्ञाप्यते
तदानीं सम्बोधनेपि असिद्धः संयोगान्तलोपः यदि असिद्धः तर्हि न लोपः न प्राप्नोति एव। अतः न लोपो मा भूत् इत्येतदर्थं नङि समुद्धे इत्यत्र समुद्धिग्रहणं व्यर्थम्। व्यर्थं सत् किं ज्ञापयति? न लोपो संयोगान्तलोपो नासिद्धः न असिद्धः, अर्थात् संयोगान्तलोपः सिद्ध एव। संयोगान्तलोप न लोपदृष्ट्या संयोगान्तलोपः सिद्ध एव। केन ज्ञापितं? नङि सम्बुद्धे इत्यत्र सम्बुद्धिग्रहणेन एतत् ज्ञापितं यत् संयोगान्तलोपः नासिद्धः न असिद्धः। नासिद्धः नाम अवश्यं सिद्धः इत्यर्थः। नयद्वयं प्रकृतिं दृढयति। नाजानन्तर्ये येन न प्राप्ते यो विधिरारभ्यते सतस्य बाधको भवति इति काचित् परिभाषा। येन न प्राप्ते नाम अवश्य प्राप्ते, न अप्राप्ते नाम नयद्वयम् अस्ति तत्र। अतः नयद्वयेन किं प्रतिपाद्यते? अवश्य प्राप्तिः। एवम् अत्रापि न सिद्धः नाम अवश्यं सिद्ध एव। एवं च नङि सम्बुद्ध्यो इत्यत्र सम्बुद्धिग्रहणेन इदानीं किम् आगतं? संयोगान्तलोपः न सिद्धः, अर्थात् सिद्ध एव। तस्मात् राजनित्यत्र न लोपो न भवति, सम्बोधने न लोपो न भवति इति आगतं। तस्मात् हल ग्रहणस्य इदानीम् आवश्यकता नास्ति। संयोगान्तलोपेनैव कार्ये जाते सिद्धे पुनः हल ग्रहणस्य आवश्यकता नास्ति। संयोगान्तलोपो नासिद्धः नङि सम्बुद्ध्यो इति सूत्रे सम्बुद्धिग्रहणं ज्ञापकात्। न चैवं गोमान् इत्यादोऽपि न लोपापत्तिः। ननु यदि इत्थं प्रतिपाद्यते, किं प्रतिपादितम् इदानीं सम्बुद्धिग्रहणेन? न लोप संयोगान्तलोपः न सिद्धः इति। यदि इत्थं प्रतिपाद्यते तर्हि गोमान् इत्यत्रापि मधुवन्तं यत् पदं गोमत् इति पदं, तत्र प्रथमा गोमान् इति दशायां सुप्रत्ययस्य लोपे इदानीं गोमान् इत्यत्र नकारः अस्ति। इदानीं संयोगान्तलोपः न सिद्धः नाम अवश्यं सिद्धः एव। तर्हि गोमान् इत्यत्रापि पदान्ते नकारः आगतः। पदान्ते यदा नकारः आगतः अस्यापि लोपापत्तिः स्यात्, न लोपः प्रातिपदिकान्तस्य इत्यनेन खलु। इदानीं किं प्रतिपादितं? सम्बुद्धिग्रहणेन किं ज्ञापितं? संयोगान्तलोपः न सिद्धः नाम अवश्यं सिद्धः। यदि तथा तर्हि गोमान् इत्यत्रापि सुलोपे संयोगान्तस्य लोपे इदानीं संयोगान्तस्य लोपस्य सिद्धत्वात् गोमान् इत्यत्र नकारः पदान्ते आयाति। यदि पदान्ते आयाति तर्हि तत्रापि न लोपापत्तिः स्यात् खलु। इति चेत् न चैवं गोमान् इत्यादोऽपि न लोपापत्तिः ज्ञापकस्य विशेषविषयत्वात्। न गोमान् इत्यत्र तु न लोपो न भवति। अनेन इदं न सामान्यं ज्ञापकं। सम्बुद्धिग्रहणेन किं ज्ञापितं? संयोगान्तलोपः न सिद्धः अवश्यं सिद्धः इति। इदं न सामान्यं ज्ञापकम् अपि तु विशेषज्ञापकं। तद्विशेषज्ञापकं कथम् इति चेत् वदति यत्र हि नकार विभक्त्योः आनन्तर्यं तत्रैव सिद्धत्वम्। यत्र नकारात् परं साक्षात् विभक्तिः आयाति तत्र संयोगान्तलोपः सिद्धः। यत्र नकारात् परं साक्षात् विभक्तिः नायाति तत्र एतन्न ज्ञापयति यत् संयोगान्तलोपः सिद्धः इति न ज्ञापयति। गोमान् इत्यत्र तु नकारात् परं साक्षात् विभक्तिः नास्ति। गोमत् इति दशायां नुम् उगिदशाम् इत्यनेन नुम्, ततः परं तकारस्य लोपः। एवं च नकारात् परं विभक्ति मध्ये तकारस्य व्यवधानम् अस्ति। इदानीं लोपे कृतेपि तकारस्य व्यवधानम् आसीत्। एवं च अत्र व्यवहितत्वम् अस्ति। नकार विभक्त्योः मध्ये आन्तर्यम् अस्ति। इदानीं सम्बुद्धिग्रहणेन किं ज्ञाप्यते? विशेषज्ञापनेन किं ज्ञाप्यते? यत्र नकार विभक्त्योः अनान्तर्यम् अर्थात् आन्तर्यं न भवति, व्यवधानं न भवति चेत् तत्र संयोगान्तलोपः न सिद्धः। अत्र तु व्यवधानमस्ति इति कृत्वा तकारेण व्यवहितत्वात् अत्र तत् ज्ञापनेन संयोगान्तलोपः सिद्धः इति वक्तुं न शक्यते। तस्मात् अत्र नकार गोमान् इत्यत्रापि न लोपः स्यात् इति वक्तुं न शक्यते इति आगतम्। तर्हि एतावता
किमागतं नङि सम्मुख्य संयोगान्तलोपस्य संयोगान्तलोपः अवश्यं सिद्ध एव। यदि सिद्धः तर्हि राजा इत्यादौ न लोपः न लोपः भवति, राजा इति जायते। कुत्र न श्रूयते। पूर्वत्र सिद्धम् इति नियमः न प्रवर्तते वा तत्र? कुत्र? अत्र संयोगान्तलोपः परत्रिपादेः सूत्रमस्ति न लोपं प्रति। तर्हि सः असिद्धः एव। इदानीं सम्बुद्धिग्रहणेन ज्ञापितं खलु न लोपः नासिद्धः इति। सम्बुद्धिग्रहणेन यदि यदि संयोगान्तलोपः असिद्धः स्यात् तर्हि तत्र तेनैव सिद्धे पुनः संबोधने हे राजन् इत्यादौ संबोधने न लोपं वारयितुं नङि सम्बुद्धेः तत्र सम्बुद्धिग्रहणं कृतं। यदि यदि संयोगान्तलोपः असिद्धः स्यात् तर्हि हे राजन् इत्यत्र तेनैव न लोपः वार्यते खलु। तर्हि पुनः सूत्रे सम्बुद्धिग्रहणं व्यर्थं सत् किं ज्ञापयति? संयोगान्तलोपः असिद्धः न भवति, अर्थात् सिद्धः भवति। न लोपं प्रति सिद्धः एव। एवं सर्वत्र न। अस्यां दशायाम् एवम् उक्तं यत् सम्बुद्धिग्रहणेन एतत् विशेषेण ज्ञापितं। किं ज्ञापितं? अन्यथा सम्बुद्धिग्रहणं व्यर्थं स्यात् खलु। सम्बुद्धिग्रहणं व्यर्थं स्यात् खलु। तेनैव यदि सिद्धे पुनः सूत्रे सम्बुद्धिग्रहणं किमर्थं कृतम्? अतः पदस्य व्यर्थता कल्पना अपेक्षया इत्थं ज्ञापनं वरं खलु। इत्थञ्च इदानीं तर्हि सम्बुद्धिग्रहणेन किं ज्ञापितं? संयोगान्तलोपः सिद्धः इति। यदि संयोगान्तलोपः सिद्धः तर्हि राजा इत्यादोपि यः दोषः आपादितः आदौ, कः दोषः आपादितः? राजा इत्यादौ न लोपः न स्यात् इति। इदानीं न लोपः सुखेन भवति, तदर्थं हल् ग्रहणस्य आवश्यकता नास्ति इति एतावता आगतम्। यत्र हि नकारविभक्तयोः आन्तर्यं तत्रैव सिद्धत्वम् इति विशेषज्ञापनं तत् कथम् इति चेत् व्याख्यानात् शिष्टकृतां कथम् अथ एवं नियमः कृतः भवति? यत्र आनन्तर्यमस्ति तत्रैव सिद्धः भवति, यत्र आन्तर्यं भवति तत्र सिद्धः न भवति इति कथं तथा प्रतिपादितुं शक्यते चेत् शिष्टकृतां व्याख्यानात् तथा यत्र अनान्तर्यं तत्रैव सिद्धः भवति, संयोगान्तलोपः सिद्धः भवति। किञ्चित् अग्रे शब्दरत्नं कः पठति वा? अहमेव पठामि वा? पङ्क्तिपाठः। विभक्त्योः आनन्तर्यमिति एवं च विभक्तिसंयोगान्तलोपस्य सिद्धत्वं ज्ञाप्यते इति तात्पर्यम्। गोमान् इत्यादौ लक्ष्यभेदात् वारं वारं संयोगान्तलोपः। अस्तु अस्तु अस्तु। विभक्त्योः इदानीं ज्ञापितं। किं विशेषज्ञापनेन किं ज्ञापितं? यत् यत्र विभक्ति नकारविभक्त्योः अनान्तर्यं तत्रैव संयोगान्तलोपः सिद्धः भवति। तदेव लिंगं तदेव संकेतम् आश्रित्य शब्दरत्नकारेण उच्यते विभक्त्योः अनन्तर्यम् इति। एवं च विभक्ति संयोगान्तलोपस्य सिद्धत्वं ज्ञाप्यते। अर्थात् विभक्ति नकार विभक्त्योः मध्ये इदानीं किं ज्ञापितं? संयोगान्तलोपः सिद्धः। कुत्र सिद्धः? यत्र द्वयोः मध्ये आनन्तर्यं विद्यते तत्रैव सिद्धः इति। गोमान् इत्यादौ तु तकारेण व्यवधानमस्ति इति कृत्वा तत्र सिद्धो न भवति। तर्हि गोमान् इत्यत्र कथं सिद्धि? तकारस्य तु गोमत् आसीत् नुमागमः, गोमन्त् गोमन्त् अनन्तरं स, गोमन्त् अनन्तरं स। तर्हि इदानीं तकारस्य केन लोपः? संयोगान्तस्य लोपः। सकारस्य पुनः से हल् ग्रहणं नास्ति खलु। इदानीं हल् ग्रहणं नास्ति खलु। हल् ग्रहणं वारयितुं खलु अयं प्रयत्नः। तर्हि तकारस्य संयोगान्तलोपः, पुनः
सोः सकारस्यापि पुनः संयोगान्तस्य, अतः हल् ग्रहणं न अपेक्षते। भवतु तथैव भवतु कामम्। गोमानित्यादौ तदेव उच्यते, गोमानित्यादौ लक्ष्यभेदात् वारं वारं संयोगान्तलोपः। एवं च आदौ सकारस्य संयोगान्तलोपः, पुनः तकारस्य संयोगान्तलोपः। लक्ष्यभेदात् इति उक्तं खलु, लक्ष्यभेदः अस्ति खलु, अतः एव मूले स्पष्टम्। अस्तु अग्रे। नपुंसकार्थत्वादिति स्मोह इति हि तत्र न तत्र मूलं पठतु, तत्र मनोरमां पठतु। यत्त्वाहु तस्य व्याख्यानं भवान् पठति, तस्य मूलं मनोरमां पठतु। यत्त्वाहु हि ब्रह्मन् इति नपुंसकार्थत्वाद् नैतज्ज्ञापकम् इति नैतज्ज्ञापकम् इति तन्न लुकालुप्ते प्रत्यलक्षणाभावेन सम्बुद्धौ वा नपुंसकानाम् इत्यस्यावश्यकताया च सम्बुद्धिग्रहणस्य नपुंसक विषयत्व असंभवेन विष्णुज्ञापकस्य सुस्थत्वात्। यत्तु आहु इदानीं केचन किं सम्बुद्धिग्रहणेन एतद् ज्ञापितं, किं ज्ञापितं, यत् संयोगान्तलोप नलोपदृष्ट्या संयोगान्तलोपः सिद्धः इति खलु। कथं ज्ञापितं? सम्बुद्धिग्रहणं व्यर्थं सद् ज्ञापयति खलु, वस्तुतः सम्बुद्धिग्रहणं न व्यर्थम् इति यत्तु आहु इत्यनेन पूर्वपक्षस्य मतम् अत्र पुनः उपस्थापयति। वस्तु व्यर्थीभूय खलु किञ्चित् ज्ञापयति, अतः हे राजन् इत्यादौ सम्बुद्धिग्रहणं व्यर्थीभूय किं ज्ञापयति, यत् संयोगान्तलोपः सिद्धः इति ज्ञापयति। वस्तुतः सम्बुद्धिग्रहणं व्यर्थं न। कथम् इत्युक्ते, हे ब्रह्मन् इत्यादौ नपुंसकलिङ्गे तावत् हे ब्रह्मन् इत्यादौ यदा सुलोपः क्रियते, हे ब्रह्मन् इत्यादौ यदा सुलोपः क्रियते तदानीं नान्तं पदम् आगतम्। इदानीं नान्तस्य पदस्य नलोपः प्रातिपदिकान्तस्य इत्यनेन लोपे प्राप्ते तद्वारयितुं नङि सम्बुद्ध्यौ इत्यत्र सम्बुद्धिग्रहणं चरितार्थं नपुंसकलिङ्गे। किमर्थं नपुंसकलिङ्गे इति विशेषतः उच्यते, किञ्चित् ऊहितुं शक्यते? नपुंसकलिङ्गे सम्बुद्धिग्रहणं चरितार्थम् इति किमर्थं वदति? वस्तुतः पुल्लिङ्गादिषु किं भवति, संयोगान्तलोप इत्यनेन कार्यं भवद्भिः साध्यते, परन्तु नपुंसकलिङ्गे किं भवति, संयोगान्तलोपः इत्यनेन सुलोपः नास्ति, सुमोर्नपुंसकादित्यनेन सुलुक् भवति। एवं च सोः लुकि कृते इदानीं पदान्ते नकारः आगतः, ब्रह्मन् इत्यत्र नकारः आगतः, इदानीं तस्य नलोपः प्रातिपदिकान्तस्य इत्यनेन नलोपः प्राप्तः, तत् वारयितुम् इदानीं नङि सम्बुद्ध्यौ इत्यत्र सम्बुद्धिग्रहणं चरितार्थम्। सुतरां व्यर्थीभूय खलु ज्ञापयेत्, परन्तु इदानीम् अस्य व्यर्थता नास्ति, नपुंसकलिङ्गे अस्य आवश्यकता विद्यते एव, यतोहि तत्र संयोगान्तस्य लोप इत्यस्य प्रवृत्तिः नास्ति। केन लुक् भवति तत्र? स्वमोर्नपुंसका। एवं च लुका लुक्तं यत् तस्य प्रत्ययलक्षणेन आनेतुं न शक्यते खलु, न लुमताङ्गस्य। एवं च लुका लुक्तं यत् तस्य आनेतुं न शक्यते इति कृत्वा किमिति एवं च हे ब्रह्मन् इत्यादि नपुंसक शब्देषु न लोपं कर्तुं नङि सम्बुद्ध्यौ इत्यत्र सम्बुद्धिग्रहणम् आवश्यकम्। अतः सुतरां व्यर्थम् इति वक्तुं न शक्यते, नपुंसकलिङ्गे तस्य चारितार्थ्यं दृश्यते। अतः संयोगान्तलोपः नासिद्धः इति यद् भवद्भिः ज्ञाप्यते तदिदानीं न युज्यते, यतोहि तस्य चारितार्थ्यमन्यत्र अस्ति। यत्तु आहो हे ब्रह्मन् इति नपुंसकार्थत्वात् नैतत् ज्ञापकमिति इति यद् भवद्भिः उच्यते तन्न, एतत् न समीचीनम्।
व्यर्थमेव कथं व्यर्थम् इति चेत् लुकालुप्ते प्रत्यलक्षणाभावेन लुकालुप्तम् इदानीं समोर्नपुंसकात् इत्यनेन सोः लुक् भवति प्रत्यलोपे प्रत्यलक्षणम् इत्यनेन पुनः आनेतुं न शक्यते किमर्थं लुकालुप्तत्वं नलुमताङ्गस्य इत्यनेन निषेधत्वात् आनेतुं न शक्यते यदि आनेतुं न शक्यते तर्हि सम्बुद्धि परे न लोपो न भवति इति नङि सम्बुद्ध्यौ इति सूत्रं किं वदति ङौ सम्बुद्धौ च परतः न लोपः न इदानीं सम्बुद्धिः नास्ति खलु तत्र प्रत्यलक्षणेनापि आनेतुं न शक्यते अतः सम्बुद्धिपरत्वं न लभ्यते इति कृत्वा तेन वारयितुं न शक्यते नङि सम्बुद्धौ इत्यनेन नलोपं वारयितुं न शक्यते तन्न लुकालुप्ते प्रत्यलक्षणाभावेन सम्बुद्धौ वा नपुंसकानाम् इत्यस्य आवश्यकतया किंच सुपथि सुपथिन् इत्यादौ विकल्पेन तत्र न लोपः विधीयते तदर्थं वार्तिकम् आरब्धं किं वा सम्बुद्धौ वा नपुंसकानाम् इति सम्बुद्धौ वा नपुंसकानाम् इति विकल्पेन तत्र न लोपः एवं च तेन वार्तिकेन तेषु स्थलेषु नाम सुपथिन् इत्यादिषु स्थलेषु इदं अनेन वार्तिकेन तत्सूत्रं किं वदति बाध्यते इदानीं सुपथि सुपथिन् इति रूपद्वयम् अत्रापि हे ब्रह्मन् इति रूपद्वयं भवति सुपथि सुपथिन् इति साधयितुम् एकं नङि सम्बुद्धौ इत्यनेन यदि न लोपः वारितः तर्हि एकमेव रूपं स्यात् तत्र वैकल्पिकत्वम् इष्यते इति कृत्वा वार्तिकम् आरब्धं किं वार्तिकं सम्बुद्धौ वा नपुंसकानाम् इति अर्थात् विकल्पेन भवति इदानीं तेन वार्तिकेन तत् किं नङि सम्बुद्धौ इति निषिध्यते अतः तेन बाध्यते तेन यदा बाध्यते तर्हि नङि सम्बुद्धौ इत्यस्य अत्रापि प्रयोजनं नास्ति हे ब्रह्मन् इत्यादिषु अपि प्रयोजनं नास्ति अतः सम्बुद्धिग्रहणं व्यर्थं न इति वक्तुं न शक्यते व्यर्थमेव खलु यतोहि हे ब्रह्मन् इत्यादौ सम्बुद्धिपरकं न लभ्यते किमर्थं न लभ्यते लुकालुप्तत्वात् नलुमताङ्गस्य इत्यनेन निषेधः कृतः सुपथि सुपथिन् इत्यादिषु अपि तस्य प्रवृत्तिः नास्ति सम्बुद्धौ वा नपुंसकानाम् इति वार्तिकेन बाध्यते निषिध्यते इति कृत्वा एवं च तस्य सुतरां चारितार्थं नास्ति खलु अतः चरितार्थः अतः व्यर्थीभूय एतत् न ज्ञापयति इति वक्तुं न शक्यते तस्य चारितार्थम् अत्रापि नास्ति नावगच्छति नावगच्छति वा पुनः वदामि अस्तु इदानीं किम् उक्तं नङि सम्बुद्धौ इति सूत्रं व्यर्थीभूय किं ज्ञाप्यते संयोगान्तलोपः सिद्धः इति ज्ञाप्यते इदानीम् अनेन किम् उच्यते सुतरां व्यर्थः न सम्बुद्धिग्रहणं सुतरां व्यर्थः न किमर्थम् इति चेत् हे ब्रह्मन् इत्यादिषु नपुंसकलिङ्गे तस्य चारितार्थ नङि सम्बुद्धौ इत्यस्य चारितार्थं दृश्यते नङि सम्बुद्धौ इत्यस्य चारितार्थं दृश्यते तत् कथम् इति चेत् हे ब्रह्मन् इत्यत्र सुप्रत्यये कृते सोः तत्र संयोगान्तस्य लोपः इत्यनेन लोपो न भवति समोर्नपुंसकात् इत्यनेन तावत् तत्र सोः लुक् भवति यदि लुक् भवति तर्हि तद् आनेतुं न शक्यते प्रत्यलोपे प्रत्यलक्षणेन इति आनेतुं न शक्यते नलोमताङ्गस्य इति निषेधात् यदि आनेतुं न शक्यते तर्हि सम्बुद्धिपरे न लोपः न स्यात् इति वक्तुं शक्नोति वा सः नङि सम्बुद्धौ यतोहि सम्बुद्धिपरकत्वं न लभ्यते प्रत्यलक्षणं तु नास्ति अतः सम्बुद्धिग्रहणं किं जातं व्यर्थमेव खलु तस्य चारितार्थं प्रदर्शयता भवता एवं उक्तं चेत् तस्य चारितार्थ्यं नास्ति व्यर्थत्वम् अस्ति एव यतोहि तत्र सम्बुद्धिपरकत्व अलाभात् तेन तु वारयितुं न शक्यते किंच सुपथि सुपथिन् इत्यादिषु विकल्पेन न लोपं कर्तुं वार्तिकम् आरब्धं तेन वार्तिकेनापि
नङि सम्बुद्धौ इति सूत्रं निषिध्यते। तस्मात् तस्य सूत्रस्य चारितार्थ्यं यत् प्रदर्श्यते कुत्र प्रदर्श्यते नपुंसकलिङ्गे तस्य चारितार्थ्यम् इदानीं नास्ति। तेन किमपि कार्यं साध्यते वा इदानीं? हे ब्रह्मन् इत्यादिपि कार्य तेन कार्यं न साधितं, सुपति सुपथिन् इत्यादिषु अपि वार्तिकेनैव कार्यं साधितम्। अतः नपुंसकलिङ्गे अस्य चारितार्थ्यम् अस्ति इति वक्तुं न शक्यते। अवगतम् इदानीं? अस्य चारितार्थ्यम् अस्ति इति वक्तुं न शक्यते। तन्न लुकालुप्ते प्रत्यलक्षणाभावेन सम्बुद्धौ वा नपुंसकानाम् इत्यस्य आवश्यकतया च सम्बुद्धिग्रहणस्य नपुंसकविषयत्व असम्भवेन अतः सम्बुद्धिग्रहणं नपुंसकलिङ्गे चरितार्थम् इति वक्तुं न शक्यते। यतोहि अत्र अस्य चारितार्थ्यं न दृश्यते। नपुंसकविषयत्व असम्भवेन उक्तज्ञापकस्य स्वस्थत्वात् यत् पूर्वम् अस्माभिः ज्ञापितं किं सम्बुद्धिग्रहणे किं ज्ञापितमासीत्? संयोगान्तलोपः नासिद्धः, तस्य स्वास्थ्यम् अस्ति, सुस्थत्वम् अस्ति। अतः एतावता किम् आगतं? तर्हि संयोगान्तलोपः नासिद्धः नाम सिद्धः। यदि सिद्धः तर्हि नकारलोपोऽपि भवति, तर्हि हल्ग्रहणस्य आवश्यकता नास्ति। एतावता इत्थम् आगतं खलु? कुत्र? एवम् एवम् एवम्। तत्र विकल्पेन विधातुं तद्वार्तिकम् आरब्धम्। तदेव सम्बुद्धौ न लोपः विकल्पेन भवति। कुत्र? न तद् विशेष सम्बुद्धिपरकं नास्ति इति उच्यते वा? लोपः क्रियते इति वा? सुपथि सुपथिन् इति साधयितुं तत्र वार्तिकम् आरब्धं। किं वार्तिकम्? इदानीं कः आशयः भवतः? कुत्र? तद् विशेषेण आरब्धं खलु इदं वार्तिकं यत् तत्र न लोपः विकल्पेन भवतु इति। विकल्पेन भवतु इति विशेषयत्नत्वात् तत्र तदर्थं खलु आरब्धं। विकल्पेन तत्र नकारलोपो भवतु इति विशेषयत्नत्वात् तत्र पक्षद्वयम् आश्रितं। पक्षद्वयम् आश्रितं नाम नङि सम्बुद्ध्यो इत्यस्य सप्तमी ङि सम्बुद्ध्योः इति षष्ठी द्विवचनेपि भवति, सप्तमी द्विवचनेपि समानं रूपं। सप्तमी द्विवचने चेत् परकत्वम् अपेक्षते। सप्तमी अत्र वार्तिकपक्षे तु षष्ठ्यन्तपक्षः आश्रियते। षष्ठ्यन्तपक्ष आश्रयेण किं भवति? ङ्यन्तं सम्बुद्ध्यन्तम् एवम् आगच्छति। ङ्यन्तस्य नकारस्य न लोपो न भवति, सम्बुद्ध्यन्त नकारस्य लोपो न भवति इति भवति। तदानीं सम्बुद्धिपरकत्वं नापेक्षते। षष्ठ्यन्तपक्षे सम्बुद्धिपरकत्वं नापेक्षते। तदेव नङि सम्बुद्ध्योः इत्यत्र ङि सम्बुद्ध्योः इति यत् पदं तत्र पक्षद्वयं सम्भवति। षष्ठी द्विवचनेपि ङि सम्बुद्ध्योः इति, सप्तमी द्विवचनेपि ङि सम्बुद्ध्योः इति। सप्तमी द्विवचने ङि सम्बुद्ध्यो यदि ङि सम्बुद्ध्यो इति सप्तमी परकत्वम् उच्यते तदानीं सम्बुद्धिपरकत्वम् अपेक्षते। यदि ङि सम्बुद्ध्यो इति षष्ठी द्विवचनान्तम् इति उच्येत तदानीं किं स्यात्? ङ्यन्तं सम्बुद्ध्यन्तं यत् नकार सम्बुद्ध्यन्तः यः नकारः सः न लुप्यते अथवा विकल्पेन लुप्यते। कुत्र? तत्र कुत्र? समानाधिकरण्यं कुत्र? केन सह समानाधिकरण्यं? केन सह? किमर्थं न भवति? किमर्थं न भवति? ङन्तस्य नकारस्य
आ न शक्नोति वा हा तर्हि कः न न यन्तस्य षष्ठी खलु यन्तं यत् तस्य इति एवं विच्छेदं कृत्वा उक्तवान् यन्तस्य इत्थञ्च सप्तमी परकत्वे संबुद्धि परकत्वम् अपेक्षते यदि षष्ठी परकत्वम् इष्यते तदानीम् इदं वार्तिकम् अस्मिन् पक्षे षष्ट्यन्तपक्षे अस्य वार्तिकस्य अपेक्षा वर्तते एवं च अनेन वार्तिकेन तावत् किं निषिद्धं नङि सम्बुद्धिः इति निषिद्धम् कथं किमर्थं नास्ति हे राजन् तत्र सम्बुद्धित्वं हा तत्र लोपः लुक् नास्ति खलु तत्र तत् नपुंसकलिङ्गे अतः दोषः अपायत तत्र लोपः अस्ति अतः तत् आनेतुं शक्यते खलु अत्र लुक् अस्ति इति कृत्वा प्रत्ययलक्षणेन आनेतुं न शक्यते कुत्र नपुंसकलिङ्गे हे राजन् हा हा कस्य हा एवं किमर्थं कर्तुं न शक्यते सम्बुद्धि परकत्वं नापेक्षते खलु इदानीं लोपे कृते अस्य सम्बुद्ध्यन्तं तु सुरक्षितं खलु सम्बुद्ध्यन्तं तु सुरक्षितं खलु लोपे कृतेपि सम्बुद्ध्यन्तं नष्टं वा कथं नाम अरे लोपे कृते इदानीं हे ब्रह्मन् इत्यादौ सुलोपे कृते हे ब्रह्मन् इति सम्बुद्ध्यन्तं पदम् उच्यते न वा सुलोप सुनास्ति खलु सम्बुद्धि प्रत्ययः नास्ति खलु अतः इदं सम्बुद्ध्यन्तं पदम् इति वक्तुं तथा उच्यते वा भवता सुलोपे कृतेपि सम्बुद्ध्यन्तत्वं तु अस्ति खलु न वा तन्न नष्टं खलु सम्बुद्धि प्रत्यय आनेतुं न शक्यते परन्तु सम्बुद्ध्यन्तत्वं तु अस्ति एव खलु तस्य अग्रे उच्यते भाष्ये तावत् सम्बुद्धो इति पदं नास्ति सम्बुद्धो इति पदं नास्ति वा नपुंसकानाम् इत्येव हा तदेव अपवादवार्तिकम् इदं तस्य ननुमताङ्गस्य प्रत्ययलक्षणेन किं प्राप्तं एवं एवं प्रत्ययलक्षणस्य वाचकं तर्हि प्रत्ययलक्षणं भवति इत्यर्थः प्रत्ययलक्षणेन अभावेन अनेन वार्तिकेन प्राप्नोति इति उच्यते एवं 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 भवतां कः आशयः अपवाद कस्य अपवादः एवं अपवादः नाम यतोहि तेन यत् कारण तेन सूत्रेण यत् कर्तव्यम् आसीत् नलोपनिषेधनीयम् आसीत् तद् अनेन वार्तिकेन इदानीं विकल्पेन उच्यते अतः तेन अनेन वार्तिकेन तत् सूत्रम् इदानीं बाधितम् वस्तुतः मूले भाष्ये तावत् सम्बुद्धो इति पदं नास्ति अस्य सूत्रमहिम्ना तत्र सम्बुद्धि इति पदं योजितम् अस्ति अतः सम्बुद्धो इति पदम् अग्रे उच्यते मूले एव उच्यते शब्दरत्नकारेण उच्यते तद् सपक्षः इदानीं नास्ति सपक्षः नास्ति अस्तु तर्हि इदानीम् एतावता किम् आगतं यत् नङि सम्बुद्ध्यो इत्यत्र सम्बुद्धिग्रहणेन
किं ज्ञापिते पूर्वं किं संयोगान्तलोपः नासिद्धः सिद्धः इति अयं पक्षः सुस्थः इति तस्मात् न लोपो न प्रयोजनमिति चेत् तस्मात् अतः हलग्रहणस्य प्रयोजनं हलग्रहणस्य आवश्यकता नास्ति संयोगान्तलोपेन कृते संयोगान्तलोपे कृते न लोपो न भवति इति प्रयोजनं वक्तुं न शक्यते अतः इदानीं हलग्रहणस्य प्रयोजनम् एतावता नास्ति इह तर्हि अभिनो अभिनो अत्र इत्यत्र रोरुत्वं न स्यात् तर्हि हलग्रहणस्य प्रयोजनान्तरं प्रदर्शयति अभिनो अत्र अभिनः अभिनः इति पदं कथं सिद्ध्यति भवान् वदति अभिनः भिदर्धातोः मध्यमपुरुष लङ्लकारे मध्यमपुरुष एकवचने मध्यमपुरुष एकवचने अभिनः इति रूपं कथम् इति चेत् भिद् धातु अस्ति किम् भिद् धातु अस्ति लङ्लकारे अडागमे अभिद् श्नम् अभिन्द् अभिन्द् स सिप् अस्ति मध्यम पुरुष एकवचने सिप् अभिन्द् इति तत्र दकारस्य रुत्वं विधीयते सिपि धातो सिपि धातो रोर्वा इति रुत्वं विधीयते दकारस्य सिपि परे धातोः अन्त्यस्य दकारस्य रुत्वं विधीयते तदानीं किम् उच्यते अभिन्द् इत्यत्र दकारस्य रुत्वं जातं तर्हि अभिनर् तदेव तेनैव क्रमेण सिपि धातुरुर्वा दश्च सिपि धातुरुर्वा दश्च तदेव एवं च दकारस्य रुत्वं विहितं तर्हि किं जातम् इदानीम् अभिनर् अभिनर् प्लस् स अभिनर् प्लस् स वस्तुतः इदानीं किमुच्यते हल्ङ्यापि दीर्घासुतिस्य प्रोक्तं हल् इत्यनेन सलोपः क्रियते खलु वस्तुतः इदानीं यदि संयोगान्तस्य लोपः इति उच्येत तर्हि किं स्यात् अभिनर् अत्र इति दशाया अभिनर् स अत्र इति दशाया संयोगान्तस्य लोपः यदि क्रियेत यदि संयोगान्त सलोपार्थं यदि संयोगान्तलोपः आश्रियेत तदानीम् अतोरोरप्लुत एतस्य प्रति यद्यपि सिद्धत्वम् अस्ति न लोपदृष्ट्या यद्यपि सिद्धत्वम् अस्ति कस्य सिद्धत्वं संयोगान्तस्य लोप इत्यस्य सिद्धत्वं यद्यपि अस्ति अतोरोरप्लुतादप्लुत इति दृष्ट्या तु तस्य सिद्धत्वं नास्ति कस्य सिद्धत्वं नास्ति अतोरोरप्लुत इति दृष्ट्या नास्ति यदि नास्ति तर्हि सः असिद्ध एव यदि असिद्धः तदानीं मध्ये सकारः दृश्येत तस्य लोपः न भवति संयोगान्तस्य लोपः इत्यनेन सलोपः असिद्धः यदि असिद्धः तर्हि अतोरोरप्लुतादप्लुत इत्यनेन उत्वं विधातुं न शक्यते अतः अभिनोत्र इत्यादि न सिद्ध्यति हल्ङ्याभ्य दीर्घासुतिस्य प्रोक्तं हल् इत्यत्र यदि हल् ग्रहणं कृतं तर्हि तेन यदि सेः लोपः क्रियते तदानीम् अत्र या अव्यवस्था सञ्जाता असिद्ध अव्यवस्था सा अव्यवस्था अत्र न भवति अवगतम् हल् ग्रहणस्य इदानीं प्रयोजनं प्रदर्शयति एतावता हल् ग्रहणस्य अपेक्षा नास्ति हल् ग्रहणं नापेक्षते हल् ग्रहणाभावेनापि यद्यत् कार्यं निषिद्धं तत्सर्वं कार्यम् इदानीम् अस्माभिः प्रतिपादितम् इदानीं न अभिनद् श्नम् खलु तत्र श्नम् खलु नकारः सम्पूर्णः अभिनद् एवं च इदानीम् अभिनर् प्लस् सि अभिनर् प्लस् सि अभिनर् कथं जातं सर्वैः ज्ञातम् अभिनर् एवं तेनैव क्रमेण सिपि धातुरुर्वा दश्च
अभिनर कथं जातं सर्वे प्रक्रिया अवगन्तव्या तदानीं पङ्क्तिः तत्र पङ्क्तिं योजयितुं शक्यते प्रक्रिया नावगम्यते चेत् कष्टम् अभिनर भिदधातोः लङि मध्यम पुरुष एकवचने सिप् प्रत्यये भिदधातुः अडागमः श्नम् विकरणम् अभिनत् अभिनत् सि इदानीं तश्च इत्यनेन ऋत्वम् अभिनर् स इदानीं वस्तुतः वस्तुगत्या अस्माभिः किम् उच्यते हल्ङ्याप्य दीर्घासुतिस्य प्रथम हल् इत्यनेन सोः लोपे कृते अत्र इत्यनेन सह पुनः इदानीम् उत्वम् इत्यादिकं कृत्वा पूर्वरूपादिकम् अभिनोत्र इति उच्यते यदि अत्र हल् ग्रहणं नास्ति तर्हि सोः लोपः केन वक्तव्यः संयोगान्तस्य लोपः इत्यनेन कुत्र एवम् एवं नियमं करोति सः न इदानीं हल् ग्रहणस्य प्रयोजनं वदता खलु इदम् आक्षिप्तं हल् ग्रहणस्य प्रयोजनं वदता इदम् आक्षिप्तं यत् हल् ग्रहणाभावेन संयोगान्तस्य लोपः इत्यनेन सर्वं कार्यं सिद्ध्यति इति एतं प्रकल्पम् आश्रित्य इदानीं वदामः अभिनर् स रेफात् पर नियमेन रेफा तेनैव लोपः इति भवान् वदति संयोगान्तस्य लोपस्य नियमनार्थं तत् सूत्रम् आरब्धम् संयोगान्तस्य लोपस्य नियमनार्थं तत् सूत्रम् आरब्धम् अतः मूलं तु संयोगान्तस्य लोपः इति उक्तम् इदानीं किं जातं तर्हि संयोगान्तस्य लोपः यदि क्रियते रेफात् तत्परस्य तस्य यदा लोपः क्रियते तदानीम् अत्र इत्यनेन यदा अत्र इति पदम् अग्रे यदा आगच्छति तदानीम् अतोरोरप्लुताद् अभिनर् इत्यत्र उत्वं विधेयं खलु तदानीम् उत्वदृष्ट्या संयोगान्तलोपः यः कृतः सकारस्य लोपः सः किं भवति असिद्धः भवति यदि असिद्धः तर्हि तद्दृष्ट्या अप्लुते दृष्ट्या किं स दृश्येत यदि दृश्येत तदानीम् उत्वं विधातुं न शक्यते यदि उत्वं न विधीयते तदानीम् अभिनोत्र इति न सिद्ध्यति अतः हल् ग्रहणम् आवश्यकं संयोगान्तस्य लोप इत्यनेन तत्र कार्यं साधयितुं न शक्यते हल् ग्रहणेन तावत् तेन लोपे कृते इदानीं सर्वा व्यवस्था सुस्था जायते अवगतम् सर्वैः अवगतम् अतः हल् ग्रहणस्य प्रयोजनं कुत्र प्रदर्शितम् अभिनोत्र पूर्वं यत्र यत्र प्रदर्शितं तत्सर्वम् अन्यथा वादितं संयोगान्तस्य लोप इत्यनेनैव कार्यं साधयितुं शक्यते इति उक्तम् तर्हि हल् ग्रहणस्य विशेषप्रयोजनम् अभिनोत्र इत्यत्र अस्ति अपरमपि प्रयोजनं प्रदर्शयति अतः तदेव वदति इह तर्हि अभिनोत्र इत्यत्र रोः उत्वं न स्यात् तदिदम् उक्तं न लोपादिः इति मूले कुत्र मूले कौमुद्यां मूले किम् उक्तमस्ति हल् किं राजा न लोपादिः इति उच्यते तत्र आदिपदेन इदं हल् ग्रहणस्य प्रयोजनं प्रदर्शयति राजा इत्यत्रापि न लोपः न स्यात् अत्रापि आदिपदेन तावत् अस्य संग्रहः क्रियते कुत्र ऊर्ज ऊर्ज रेफात् परस्य सस्येव लोपः खलु रेफात् परस्य सस्येव लोपः खलु नियमः कृतः खलु अतः कथं भवति सः प्रसङ्गः किमर्थम् अत्र अस्तु तर्हि एतावता अभिनोत्र इत्यत्र उत्वं विधातुं हल् ग्रहणस्य अपेक्षा वर्तते हल् ग्रहणस्य प्रयोजनम् अभिनोत्र इत्यत्र उत्वं साधे अपरमपि तत् कथं चेत् नलो मूले यत् आदिपदम् उक्तं तेन आदिपदेन इदम् उदाहरणं सङ्ग्रहीतुं शक्यते तथा अविभर्भवान् इत्यत्र तिलोपो न स्यात् रात्सस्य इति नियमः
ह्यः अस्माभिः अस्मिन् विषये चर्चा विहिता। भ्रे धातोः लङ् लकारे प्रथम पुरुष एकवचने अबिभः इति रूपं जायते। तत् कथं? भ्रे अडागमः भ्रे धातु अस्ति, ज्योत्यादिगण अस्ति, श्लो इति द्वित्वम्, अभ्रुभृत अभ्रुभृत। भ्रियामिति अभ्यासस्य इर् फलादिशेष इति अभि तस्य अभ्यासे चर्चयति अभि अत्र गुणः अनभ्यासे गुणः अभिभर् इदानीं तकारः अस्ति अभिभर्त। इदानीम् इति संयोगान्तलोपः इत्युच्यते। हल् ग्रहणं नास्ति चेत् संयोगान्तलोपः इति रेफात् परस्य सस्येव लोपः इति नियमनेन अत्र तकारस्य लोपो न स्यात्। हल् ग्रहणेन तावत् अत्र तकारं लोपयितुं शक्यते। अतः हल् ग्रहणस्य अपरम् इदं प्रयोजनम् अभिभः इत्यत्र तकारस्यापि लोपो भवतु इति। अतः हल् ग्रहणस्य एतावता यत् सुतराम् असिद्धम् इति उक्तं तस्य प्रयोजनं प्रतिपादयितुम् इदानीम् उदाहरणद्वयम् अत्र प्रदर्शयति ग्रन्थकारः। अभिनोत्र इत्यत्र अपेक्षते, तदर्थम् उत्तविधातु हल् ग्रहणम् अपेक्षते। तथैव अविभर् इत्यत्रापि तकारं लोपयितुमपि हल् ग्रहणम् अपेक्षते इति हल् ग्रहणस्य प्रयोजनं साधितम्। अवगतं सर्वैः? अग्रे शब्दरत्नं किञ्चित् पश्यन्तु। कः पठति वा? नपुंसकारत्वादिति स्वमोह इति तत्र लुगिति तत्र नलोप निषेधाय आवश्यकत्वादिति भावः। लुकालुप्ते क्षणमेकं तद् उक्तं खलु नपुंसकार्थत्वादिति। नङि सम्बुद्धौ इत्यत्र सम्बुद्धिग्रहणं नपुंसकार्थत्वम् अपेक्षते इति यद् आरब्धं मनोरमाकारेण तदेव लिङ्गम् आश्रित्य वदति नपुंसकार्थत्वादिति। स्वमोहो इति तत्र लुगिति। तत्र नपुंसकलिङ्गे केन संयोगान्तस्य लोपः इति लोपः नास्ति, स्वमो इत्यनेन लुग्। अतः तत् प्रत्ययलक्षणेन आनेतुं न शक्यते। स्वमोः इति तत्र लुगिति न लोपनिषेधाय आवश्यकत्वात्। चर्चा भी। अग्रे लुकालुप्ते इति। लुकालुप्ते तत्र लुकालुप्तम् इति कृत्वा प्रत्ययलोपेन आनेतुं न शक्यते। ङि सम्बुद्ध्योः इति सप्तमी इति भावः। तत् उक्तं खलु ङि सम्बुद्ध्योः इति सप्तमी पक्षे तु सम्बुद्धिपरकत्वम् अपेक्षते, षष्ट्यन्तपक्षे तु नापेक्षते। तदानीं तद् वार्तिकम् आरब्धं। षष्ट्यन्तत्वपक्षे तद् वार्तिकम् आरब्धम्। आवश्यकता चेति ङि सम्बुद्ध्योः इत्यस्य षष्ट्यन्तत्वपक्षेऽपि विकल्पार्थम् आवश्यकतया चेत्यर्थः। भवताम् आशयम् इदानीं किञ्चित् विस्तरेण शब्दरत्नकारः वदति। आवश्यकतया च कुत्र आवश्यकतया च? षष्ट्यन्तत्वपक्षे वार्तिकस्य आवश्यकतया वार्तिकं यद् आरब्धं वान् सम्बुद्धौ वा नपुंसकानाम् इति यत् वार्तिकम् आरब्धं तस्य आवश्यकता षष्ट्यन्तत्वपक्षे आवश्यकतया चेति तदेव वदति। मूलं पठतु पठतु। ङि सम्बुद्ध्योः इत्यस्य षष्ट्यन्तत्वपक्षे विकल्पार्थम् आवश्यकतया चेत्यर्थः। यद्यपि षष्ट्यन्तत्वपक्षे विकल्पार्थं तस्य वार्तिकस्य आवश्यकतया तस्य आवश्यकता वर्तते। यद्यपि वानपुंसकानाम् इत्येव भाष्ये पठितं सम्बुद्धिग्रहणं च सूत्रादेव सम्बध्यत इति तदर्थतच्चरितार्थम्। अवगतम् इदानीं? भाष्ये तु केवलं वानपुंसकानाम् इत्येव भाष्ये पठितं। नङि सम्बुद्ध्यौ इत्यत्र नङि सम्बुद्ध्यौ इत्यत्र सम्बुद्ध इति पदं तेन सम्बध्यते। तथापि अत्र पाठेन उक्तज्ञापकता अपि उक्तार्थज्ञापकता। तथापि अत्र पाठेन उक्तार्थज्ञापकता अपि। तथापि अत्र पाठः नाम नङि सम्बुद्ध्यौ इत्यत्र यत् सम्बुद्धिपदम् उक्तं तत् सम्बुद्धिपदं कस्य ज्ञापकता? संयोगान्तलोपः नासिद्ध इत्यस्यापि ज्ञापकता। यद्यपि अनेन सम्बन्धः तस्य अस्ति तथापि तत्पदम् अत्र पाठत्वात् तदपि ज्ञापयति। संयोगान्तलोपः नासिद्धः इति ज्ञापयति। सम्बुद्धिग्रहणं भाष्ये प्रत्याख्यातम्। इदानीं पूर्वकल्पे स्थित्वा वदति सिद्धान्त मनोरमायां सिद्धान्तः आगतः, अत्र सिद्धान्तः नागतः इति कृत्वा भवान् भ्रमति। इदानीं पूर्वपक्षे स्थित्वा वदति
तस्य चारितार्थ्यं प्रतिपादयन् वदति। हा? सम्बुद्धिग्रहणं भाष्ये प्रत्याख्यातम् इति तु न भ्रमितव्यम्। इदानीं सम्बुद्धिग्रहणेन पूर्वपक्षे किं ज्ञापितमासीत्? सिद्धत्वं, संयोगान्तलोपस्य सिद्धत्वम् इति। एतावता संयोगान्तस्य लोपस्य सिद्धत्वं यद् शब्दरत्नकाराणां मते एतावता तु तस्य सम्बुद्धिग्रहणेन तद् ज्ञापकता अस्ति। संयोगान्तस्य लोपस्य सिद्धत्वज्ञापकता एतावता अस्ति। ननु किमुच्यते? ननु नङि सम्बुद्ध्यो इत्यत्र सम्बुद्धिग्रहणं भाष्ये प्रत्याख्यातं खलु। अतः प्रत्याख्यातं सम्बुद्धिपदम् आश्रित्य कथं ज्ञापयितुं शक्यते इति तु न भ्रमितव्यम्। कथम् इति चेत् सा वदति। सूत्रस्थ ङिग्रहणस्य ङिसम्बुद्ध्योः अनुत्तर इति वार्तिकस्थ सम्बुद्धिग्रहणस्य च प्रत्याख्यानेऽपि सूत्रस्थस्य अप्रत्याख्यानात् इति भावः। भाष्ये तावत् नङि सम्बुद्ध्यो इत्यत्र ङिग्रहणं प्रत्याख्यातं। तद् सूत्र सहचरितस्य एकस्य वार्तिकस्य किं ङिसम्बुद्ध्योः अनुत्तर इति तत्र विद्यमानं सम्बुद्धिपदं भाष्यकृता प्रत्याख्यातं। न तावता सूत्रे विद्यमानं सम्बुद्धिग्रहणं प्रत्याख्यातम् इति भ्रमितव्यम्। कस्य सम्बुद्धिग्रहणं प्रत्याख्यातं भाष्यकारेण? नङि सम्बुद्ध्यो इति सूत्रे ङिग्रहणस्य प्रत्याख्यानवेलायां तत्र समागते वार्तिके यत् सम्बुद्धिपदं वर्तते तस्य प्रत्याख्यानं भाष्यकृता कृतं। न तावता सूत्रे विद्यमानस्य सम्बुद्धिग्रहणस्य प्रत्याख्यानं भाष्यकृता कृतमिति तथा न भ्रान्तव्यम्। अतः नङि सम्बुद्ध्यो इत्यत्र सम्बुद्धिग्रहणम् अस्ति। सम्बुद्धिग्रहणं व्यर्थं सत् किं ज्ञापयति? एतावता संयोगान्तलोपः सिद्धः इति ज्ञापयति। पूर्वपक्षे स्थित्वा इदानीं समाधानं नागतं। शब्दरत्नकार किम् उच्यते? सूत्रादेव अस्मिन् वार्तिके सूत्राद् न किं यद्यपि वानपुंसकानाम् इत्येव भाष्ये पठितं सम्बुद्धिग्रहणं च सूत्रादेव चारितार्थ्यमिति न उक्तं। ततः तेन सम्बन्धः अस्ति तावदेव उच्यते, चारितार्थ्यमिति न। अतः खलु तथापि अत्र पाठेन उक्तार्थता ज्ञापकता अपि। उक्तार्थ नाम संयोगान्तलोपस्य या ज्ञापकता उक्ता तदपि तत्र सम्बुद्धिग्रहणेन तदपि ज्ञाप्यते। तेन केवलं सम्बन्धः अस्ति अस्य। तावता तस्य चारितार्थ्यमिति नास्ति। भाष्ये यतोहि वानपुंसकाना इत्येतावन्मात्रं पठितम्, अतः तेन सह तस्य सम्बन्धः नङि सम्बुद्ध्येन सम्बन्धः तेन सम्बुद्धिग्रहणे उक्तार्थज्ञापकता तु इदानीम् अस्ति एव। संयोगान्तलोपः सिद्धः इति ज्ञापकता तु एतावता अस्ति एव खलु। ज्ञापकता कथं? व्यर्थीभूय खलु ज्ञापयेत्। ज्ञापकता कथं स्यात्? व्यर्थीभूय एव खलु। अस्तु, अग्रे सूत्रस्थ ङिग्रहणस्य कः पठति? सूत्रस्थ ङिग्रहणस्य ङिसम्बुद्ध्यो उत्तर इति वार्तिकस्थ सम्बुद्धिग्रहणस्य च प्रत्याख्यानेऽपि सूत्रस्थ अप्रत्याख्यानादिति भावः। अतः सूत्रस्थं यत् पदं सम्बुद्धिपदं तद् भाष्यकारेण न प्रत्याख्यातम्, अपि तु तत् वार्तिकस्थं यत् सम्बुद्धिपदं तदेव प्रत्याख्यातम्। अतः तथा न भ्रमितव्यं यत् तत्र एतत् प्रत्याख्यातम्। अतः प्रत्याख्यातेन पदेन कथं ज्ञापकता प्रतिपादयितुं शक्यते इति तथा न भ्रान्तव्यम् इति एतावता आगतम्। अलं वा? अद्य अलं? भ्रान्तुं गच्छन्ति?
अस्तु तर्हि अस्तु चिन्ता नास्ति। ह्यस्तन यः पाठ्यांशः आसीत् इदानीं समाप्तः। एतावत्पर्यन्तं ह्यः एव पाठनीयः आसीत् मया, इदानीं समाप्तः। तर्हि अद्यतनं पाठं निषिद्धमेव, तत् कथं कर्तुं शक्यते इति चिन्तयामि। अद्य आदिनं तु पाठः न अभवत्। श्वः पुनः श्वस्तनपाठः अस्ति एव खलु तथा। यतोहि इकारान्तं यावत् मया पाठनीयम्, इकारान्तप्रकरणं यावत्, ह्रस्व इकारान्तप्रकरणम् अस्ति। भवताम् इच्छा, यदि अहं मूलं पाठयामि मम क्लेशः नास्ति, अहं तु झटिति समापयामि। भोजनादिकं सुखेन कर्तुं शक्यते, क्लेशः न भवति खलु। किञ्चित् पठामः। मूलं पठामः। एवं पाठे क्लेशः वा? एवं पाठे संगतिः ज्ञायते। मनोरमाकारस्य कः आशयः, शब्दरत्नकारस्य कः आशयः। आदौ मूलं सम्पूर्णं पठित्वा पुनः शब्दरत्नं चेत् मनोरमाकारेण किम् उक्तम् इति पुनः चिन्तनीयं भवति। अतः विशेषतः अस्मिन् सूत्रे, यस्मिन् सूत्रे महान् विचारः, बहुव्रीहौ इत्यत्र महान् विचारः अस्मिन् सूत्रे, प्रत्यलोपे प्रत्यलक्षणम्, एतादृशस्थले सहैव पाठे एकविषयकयोगो तादृशस्थलेषु सहैव पाठेन लाभः भवति। लाभः नाम संगतिः ज्ञायेत, यथा क्लेशः। अग्रे पठामः। किञ्चित् पठामः। अत्रेदमवधेयं ज्ञापग्रहणं सौर्य विशेषणं नैतु तिष्ठेः व्याख्यानात्। अत्र इदानीम् अवधेयम्। किञ्चित् वार्तालापं कर्तुम् इच्छन्ति चेत् कुर्वन्तु, 5 निमेषाः। अत्र इदम् अवधेयं ज्ञापग्रहणं सौरेव विशेषणं न तु तिस्योः। इदानीं सूत्रे यत् ज्ञाप् इति पदमस्ति तस्य कस्य विशेषणं? सूतिसीति त्रयमस्ति खलु, प्रत्ययत्रयमस्ति खलु। तिस्योः इत्यनेन सह ज्ञापोः सम्बन्धः नास्ति। ज्ञापोः सम्बन्धः केवलं सु इत्यनेन सह अस्ति। किमर्थं? न विधीयते, असम्भवादिति सम्भवः अग्रे प्रतिपादयिष्यते। भिन्नं कारणम् इदानीं प्रदर्शयति। अग्रे तदपि कारणं प्रदर्श्यते। ज्ञावन्तात् परः टीसी न भवति इति असम्भवः खलु, अतः विशेषणं नास्ति। परन्तु अन्यत्र उदाहरणान्तरं प्रदर्शयति यत् ज्ञावन्तात् परमपि तिस्योः सम्भवः अस्ति। अगङ्गात् अगङ्गाः इति प्रयोगं प्रदर्शयति, पश्यामः। एतावता अत्र इदम् अवधेयं ज्ञापग्रहणं सौरेव विशेषणं। ज्ञापग्रहणं सु इत्यनेन सह तस्य सम्बन्धः, तिस्योः इत्यनेन सम्बन्धः नास्ति। सामान्यतः अस्माभिः चिन्त्यते तत्तु न सम्भवति खलु, ज्ञावन्तात् परं तीस् इत्यस्य सम्भवः एव नास्ति खलु इति। वस्तुतः कारणं किमिति वदति व्याख्यानात्। शिष्टकृतां व्याख्यानं। कीदृशं व्याख्यानम् इति चेत् अस्मिन्नेव सूत्रे द्विहल् अपृक्तग्रहणं तिस्योश्च ग्रहणं न कर्तव्यं भवति इति भाष्यं च यः प्रमाणम्। अस्मिन्नेव सूत्रे किमुक्तं? द्विहल् अपृक्तग्रहणं नाम हल् द्वयम् अपृक्तग्रहणं च तिस्योश्च ग्रहणं न कर्तव्यम् इति कश्चन पक्षः आगतः भाष्ये। नाम हल् द्वयमपि नापेक्षते, अपृक्तमिति पदमपि नापेक्षते, तिस्योः इति पदमपि नापेक्षते। यदि तिस्योः इति पदं नापेक्षते तर्हि अनपेक्षितेन पदेन सह विशेषणं कथं वा कल्पयितुं शक्यते? तिस्योः इति अनपेक्षितं खलु। यदि अनपेक्षितं तर्हि ज्ञाप् इति पदं तु अस्ति, तस्य प्रत्याख्यानं न कृतं, तदपेक्षते। तर्हि अनपेक्षित तिस्योः इत्यनेन ज्ञापोः सम्बन्धः भवितुं नार्हति। यतोहि भाष्यकारेण स्वयमेव उच्यते द्विहल् ग्रहणं मास्तु, अपृक्तग्रहणं मास्तु, तिस्योः ग्रहणं मास्तु।
तत्तु तिस्योः अनावश्यकता प्रदर्शिता। अनावश्यकतायुक्तेन पदेन ज्ञापोः ग्रहणं ज्ञापोः विशेषणं कर्तुं न शक्यते इति कृत्वा अनेन भाष्येनैव एतत् ज्ञायते। एतत् भाष्यमेव अत्र प्रमाणं यत् ज्ञापोः सम्बन्धः तिस्यो इत्यनेन सह नास्ति, केवलं सु। अपरं च अस्माकं हृदयं प्रमाणं यत् ज्ञावन्तात् तिसि न भवति। सामान्यतया अग्रे उच्यते, प्राचीनैः एतदपि अस्माकं मनः अवगत्य तेपि वदन्ति असम्भवाय इति। तदेव वदति द्विहल अपृक्तग्रहणं तिस्योश्च ग्रहणं न कर्तव्यं भवति इति भाष्यं च यः प्रमाणं। यदि हि ज्ञापग्रहणं तिस्योरपि विशेषणं स्यात् तर्हि कथं तिस्योर्ग्रहणस्य अकर्तव्यतां ब्रूयात्। भाष्यकारः तिस्यो ग्रहणं नापेक्षते इति अकर्तव्यता, तिस्योः अकर्तव्यता भाष्यकारेण प्रतिपादिता। यदि अस्यापि विशेषणं ज्ञापोः विशेषणं तदपि स्यात् तर्हि अस्य अकर्तव्यता भाष्यकृता कथं प्रतिपादिता स्यात्। तत् नापेक्षते इति भाष्यकारेण कथम् उक्तं स्यात्। भाष्यकारेण उक्तं तिस्योः ग्रहणं नापेक्षितमिति। तेन भाष्येनैव ज्ञायते यद् ज्ञापोः सम्बन्धः तिस्यो इत्यनेन नास्ति। अत्र दृश्यते वा, सर्वे तत्र पृच्छन्ति किम् इति अहं चिन्तयामि। यदि हि ज्ञापग्रहणं तिस्योरपि विशेषणं स्यात् तर्हि कथं तिस्योर्ग्रहणस्य अकर्तव्यता ब्रूयात्। भाष्यकारेण उक्तम्, अतः अनेन भाष्येन एतत् प्रमाणितं यत् ज्ञापोः सम्बन्धः तिस्यो इत्यनेन यत्तु इति पदेन आरम्भः, अतः अरुचिः अरुचिः शास्त्रकाराणां इयं शैली। विशेषेण शेखरकारस्य यत्तु इत्यनेन आरभ्यते चेत् अवश्यं स पक्षः तेन खण्ड्यते। अग्रे परेतु इति अवश्यं वदति सः। परेतु इति वदति चेत् स स्व चिन्तनं तत्र उपस्थापयति। यत्तु ज्ञाभ्यां तिस्योः असम्भव एव इति, अतः विशेषणता नास्ति। ज्ञावन्तात् परं तिस्योः असम्भव, ज्ञन्ताद् वा आवन्तात् परं ति अथवा सि न भवत्येव, अतः तेन सह तस्य विशेषणं नास्ति इति वक्तुम्, असम्भवत्वात् विशेषणं नास्ति इति वक्तुं शक्यते। यत्तु ज्ञाभ्यां तिस्योः असम्भव एव इति, तत्र ज्ञन्तात् असम्भव इति सत्यं। ज्ञन्तात् न भवति, ति सि प्रत्ययः न भवति इति सत्यम्। आवन्तात् तु आचार क्विबन्तात् लङः तिप्सिपौ स्तः एव। आवन्तात् तु तिसि इत्यनयोः सम्भवः अस्ति, असम्भवः सुतराम् असम्भव इति वक्तुं न शक्यते। उदाहरणम् अगङ्गात् अगङ्गाः। गङ्गा इति शब्दात् यदा आचारार्थे क्विप् विधीयते तदानीं धातुत्वं सम्पन्नं। सनाद्यन्तधातवः इति धातुत्वं सम्पन्नं। यदि धातुत्वं सम्पन्नं तर्हि इदानीं लङ्लकारे तिप् सिप् आगच्छति एव, अडागमे सति तिप् सिप् आगच्छति एव। एवं च अगङ्गात् अगङ्गाः, एवं च सुतराम् असम्भव इति वक्तुं न शक्यते। क्विप् कृते आवन्तात् तिप् सिपोः सम्भवस्तु अस्ति, तिप् सिपोः सम्भवस्तु अस्ति। ज्ञन्तात् सम्भवः नास्ति, उदाहरणं न दृश्यते इति वक्तुं शक्यते। परन्तु आवन्तात् तु तिप्सिपोः ग्रहणं तिप्सिपोः सम्भवस्तु अस्ति इति उच्यते। अगङ्गात् अगङ्गाः इति यथा, न च शपाभ्यवधानं नास्ति भो। आवन्तात् परं तिप्सिप् अव्यवधानेन व्यवधानमस्ति। तत्र शब्विकरणेन लङ्लकारे शब्विकरणेन व्यवधानमस्ति खलु, अतः आवन्तात् परं तिप्सिप् न लभ्यते। मध्ये शपा व्यवधानत्वात् झटिति आवन्तात् परं तिप्सिप् न लभ्यते खलु, अतः असम्भवः खलु इति चेत् तथापि न वक्तव्यम्। न च शपा व्यवधानम् एकदेशस्य पूर्वान्तत्वेन ग्रहणात्। इदानीं शप् आकारेण सह सवर्णदीर्घः जातः। यदा सवर्णदीर्घ पूर्वान्तवद्भावेन आवन्तत्वम् आनेतुं शक्यते। पूर्वान्त अतः आवन्तत्वम् आगच्छति। एवं च आवन्तात् परं ति सि लभ्यते एव। शपा व्यवधानम् इति वक्तुं न शक्यते, पूर्वान्तवद्भावेन आवन्तत्वम् आयात्येव। न च स्थानिवद्भावः,
ननु नास्ति वो स्थानिवद्भावेन शप् पुनः आगच्छति, स्थानिवद्भावेन शप् आगच्छति। इदानीं सवर्णे दीर्घे कृते शप् तत्र शप् तेन सह अस्ति, परन्तु स्थानिवद्भाव अचः परस्मिन् पूर्वविधौ, स्थानिवद्भाव नाम अत्र स्थानिवदादेशो अनन्वितो नास्ति। शप् इत्यत्र अच् अकारः, अचः परस्मिन् पूर्वविधौ इत्यनेन शप् पुनः आनेतुं शक्यते खलु खलु। एवं च यदि शप् आनेतुं शक्यते तर्हि पुनः व्यवधानं जातं खलु इति चेत् अचः परस्मिन् पूर्वविधौ इत्यनेन आनेतुं न शक्यते, स्थानिवद्भावं कर्तुं न शक्यते। किमर्थम् इति चेत् अचः परस्मिन् पूर्वविधौ कदा स्थानिवद्भावं प्रकल्पयति, पूर्वस्य विधौ पूर्वस्य विधिः यदा प्राप्यते तदानीमेव। अत्र पूर्वविधिः किमपि नास्ति, परविधिः अस्ति। स्थानिवद्भावेन शप् आनीयते किमस्ति, तलोपः, तकारस्य लोपरूपकविधिः अस्ति। तद्दृष्ट्या पूर्वत्र कोऽपि विधिः अत्र नास्ति, अतः पूर्वविधि अभावात् अपूर्वविधित्वात् इति लिखितं तत्र। अतः पूर्वं किमपि कोऽपि विधिः नास्ति, किमपि कार्यं नास्ति इति कृत्वा अचः परस्मिन् पूर्वविधौ इत्यनेन आनेतुं न शक्यते। अतः पूर्वान्तवद्भावेन आवन्तत्वम् अस्ति, यदि आवन्तत्वम् अस्ति तर्हि तीसि इत्यनयोः सम्भवस्तु अस्ति इति एतावता। कोई पठति अथवा अहं पठामि? पठतु। शब्दरत्नं पठतु। अहं मनोरमाम् अहमेव पठितवान्, भवतां कार्यम् अहं कृतवान्। भाष्यमिति यदि पुनर्मय प्रक्तलोप संयोगांत लोप विज्ञाय अप्रक्तलोप पुनर् किमते तदग्रे आदिसपक्षः आगच्छति। पंचमे पक्षे तु कार्यमस्ति, शब्दप्रदानं भवति, अग्रे आगच्छति। अग्रे पठितं स्यात् भवता। अस्ति सपक्षोऽपि अस्ति, पूर्वविधौ पूर्वस्माद् विधौ इति कृते परस्य कार्येऽपि स्थानिवद्भावः भवति इति सपक्षः अग्रे आगच्छति। एतत् वारयितुं सपक्षः आगच्छति, अतः अत्र न उक्तम्। अत्र वदामि चेत् तत्र पुनः सङ्गतिं प्रदर्शयितुं न शक्यते। आगच्छति पुनः अयम् अप्रक्त लोप संयोगांत लोपो विज्ञायेत इति उपक्रम्य तद् भाष्यं प्रवृत्तं। तत् यद् भाष्यबलेन इदानीं उक्तं किं, द्विहल् अप्रक्तग्रहणं तिस्योश्च ग्रहणं न कर्तव्यं भवति इति भाष्यं किम् उद्दिश्य प्रवृत्तम् इत्युक्ते, यदि पुनः अयम् अप्रक्तलोपः संयोगान्तलोपो विज्ञायते, यत् हल्पदेन अप्रक्तलोपः क्रियते, तत् संयोगान्तलोपेनैव सिद्धे हल्ग्रहणस्य अनपेक्षितत्वम् इति पक्षम् उपक्रम्य भाष्यकृता तत्र एतत् सर्वं नापेक्षते इति उच्यते। भाष्यं कुत्र आरब्धं, यद् अप्रक्तहलः लोपः यः उच्यते, हल्पदेन अप्रक्तहलः यः लोपः उच्यते, तत्तु संयोगान्तलोपेनैव कर्तुं शक्यते खलु, अतः हल्पदस्य आवश्यकता नास्ति खलु इति भाष्यम् उपक्रम्य तदानीम् इदं भाष्यं वदति। किं भाष्यं, द्विहल् अप्रक्तग्रहणं तिस्योश्च ग्रहणं नापेक्षितम् इति भाष्यम् उपक्रमते। पूर्वान्तत्वेनेति न चैवं बुद्धौ इत्यादौ सन्निपात परिभाषया टाप्नेति भाष्य विरोध इति वाच्यम्। इदानीं तर्हि अगङ्गात् इत्यादौ किं जातं, शपा व्यवधानमस्ति खलु, अतः आवन्तात् परं तीसि नास्ति खलु इति चेत् पूर्वान्तवद्भावेन तावत् आकारन्तत्वम् आवन्तत्वं सम्पाद्य तिस्योः सम्भवः प्रदर्शितः खलु, तिस्योः सम्भवः प्रदर्शितः। तदेव लिङ्गम् आश्रित्य वदति, पूर्वान्तवद्भावेन यदि आवत्तत्वं सम्पाद्यते तर्हि अपरेण केनचित् भाष्येण स भवतां विरोधो स्यात्। कथम् इति चेत् पठतु। पूर्वान्तवत्वेन तेन न चैवं बुद्धौ इत्यादौ सन्निपात परिभाषया टाप्नेति भाष्य विरोध इति वाच्यम्। इदानीं यदि पूर्वान्तवद्भावेन आवन्तत्वं सम्पाद्यते, आवन्तत्वं
सम्पाद्यते तिस्योः सम्भवः अस्ति इति प्रतिपाद्यते तर्हि अपरेण भाष्येण सह भवतां विरोधः स्याद् वा इति प्रश्नः इति न च वाच्यम् इति वदति। कश्चन पक्षः उपस्थापयति कथम् इति चेत् बुद्धौ इति रूपसाधनवेलायां बुद्धि ङि इति दशायां अचखेः इति अत्वम् औत्वं बुद्ध प्लस औ इदानीम् अदन्तत्वम् अस्ति इति कृत्वा स्त्रीत्वविवक्षायां टाप् प्राप्तः अकारान्तत्वम् अस्ति अतः टाप् प्राप्तः। टाप् मा भूत् बुद्धौ इत्यत्र टाप् मा भूत् तदर्थं सन्निपातपरिभाषा भाष्यकृता आश्रिता। यदि टाप् भवति चेत् द्वयोः मध्ये यः सम्बन्धः अकारेण सह औकार ङि इत्यस्य यः सम्बन्धः स सम्बन्धः इदानीं विच्छिद्येत तस्मात् टाप् न भवति इति सन्निपातपरिभाषया टाप् वारणं कृतं भाष्यकारेण। अवगच्छन्ति कथं महोदय यददन्तत्वम् आश्रित्य अकारान्तत्वम् अकारः औकारः कथं जातं ङि विभक्तिम् आश्रित्य खलु द्वयोः सम्बन्धेन खलु तथा अच्चगे इत्यनेन अकारान्तत्वम् औत्वं जातम्। इदानीं यदि मध्ये आगच्छति द्वयोः सम्बन्धः नश्यते न वा मध्ये व्यवधानं नायाति वा नागच्छति वा अकारेण ङि विभक्तेः व्यवधानं द्वयोः सम्बन्धस्य विघातकः न भवति विघातकस्य निमित्तं न भवति। द्वयोः सम्बन्धम् आश्रित्य खलु तत्र अदन्तत्वम् औकारत्वं विहितम्। इदानीं मध्ये यदि टाप् आगच्छति चेत् व्यवधानं न भवति वा एवञ्च भाष्यकारेण टाप् कथं निषिद्धं सन्निपातपरिभाषाम् आश्रित्य निषिद्धम्। इदानीं यदि पूर्वान्तवत् भावेन भवन्तः आबन्तत्वं सम्पाद्यते तर्हि अत्रापि टाप् भवतु तस्य सवर्णदीर्घः क्रियते बुद्ध आ सवर्णदीर्घः क्रियते पूर्वान्तवत् भावेन अदन्तत्वं तिष्ठत्येव आकारः न याति खलु। पूर्वान्तवत् भावेन यथा पूर्वं भवद्भिः आबन्तत्वं सम्पादितम् अत्रापि किं भवति पूर्वान्तवत् भावेन अदन्तत्वं तिष्ठत्येव अतः मध्ये आकारः न याति अतः तर्हि टाप् मा भूत् तदर्थं या सन्निपातपरिभाषा या आश्रिता भाष्यकारेण इदानीं तेन भाष्येण भवतां विरोधः जायते खलु। अवगतं नावगतः इदानीं किं जातं पूर्वान्तवत् भावेन आवन्तत्वं सम्पाद्य आवन्तात् परं तिस्योः सम्भवः भवद्भिः प्रदर्शितः अगङ्गात् अगङ्गाः इत्यादौ तिस्योः सम्भवः प्रदर्शितः। बुद्धौ रूपसाधनवेलायां बुद्धि ङि इत्यवस्थायाम् अच्चघे इत्यनेन यदा अदन्तत्वम् औत्वं विधीयते तदा अदन्तत्वात् टाप् प्राप्तः। टाप् भवति चेत् द्वयोः सम्बन्धः नश्यति इति कृत्वा सन्निपातपरिभाषया टाप् न भवति इति भाष्यकारेण उच्यते। सन्निपातपरिभाषया टाप् निषिद्धः। वस्तुतः सन्निपातपरिभाषायाः आवश्यकता एव नास्ति। कथम् इदानीं टाप् भवति चेदपि सम्बन्धं तु न विघातयति। किमर्थं यदि टाप् भवति चेदपि सवर्णदीर्घे कृते आभवति पूर्वान्तभावेन अदन्तत्वम् अस्ति एव। यथा तत्र आवन्तत्वं भवद्भिः अगङ्गादि इत्यत्र पूर्वान्तवद्भावेन आवन्तत्वं सुरक्षितं तथैव अत्रापि सवर्णदीर्घे कृते अदन्तत्वं तु तथैव अस्ति खलु। अतः मध्ये आकारस्य व्यवधानमस्ति इति वक्तुं न शक्यते। तर्हि आकारः टाप् मा भूत् इति तदर्थं यः प्रयत्नः भाष्यकारेण कृतः सन्निपातपरिभाषाम् आश्रित्य सः प्रयत्नः व्यर्थः खलु। अवगतं वा न वा?
पूर्वान्तवद्भावेन यदि इत्थम् उच्यते तर्हि अनेन भाष्येण विरोधः स्यात् खलु इति चेत् विरोधः नास्ति। कथं नास्ति इत्युक्ते दीर्घप्रवृत्त्युत्तरम् अन्तादिवद्भावप्रवृत्तो अपि दीर्घे कृते पूर्वान्तवद्भावेन अकार अदन्तत्वं सम्पादयितुं शक्यते, व्यवधानं नास्ति इति वक्तुं शक्यते। टाप् उत्पत्तिकालिक आनन्तर्य विघातस्त्वस्ति एव। यदा एतावता सवर्णदीर्घः न जातः, टाप् उत्पन्नः, तदानीम् अकार औकार मध्ये यदा टाप् उत्पन्नः तदानीं द्वयोः सम्बन्धस्य विघातः जायते वा न वा? तर्हि तद् वारयितुं तु पूर्वान्तवद्भावः न शक्नोति। टाप् उत्पत्तिकाले सवर्णदीर्घे जाते पूर्वान्तवद्भावेन अदन्तत्वं सम्पादयितुं शक्यते, परन्तु सवर्णदीर्घात् पूर्वं यदा टाप् उत्पन्नः तदानीं तु तस्मिन् समये अकार औकार मध्ये टापः व्यवधानं तु अस्ति एव। तत्तु पूर्वान्तवद्भावेन व्यावर्तयितुं न शक्यते खलु, तत्तु व्यावर्तयितुं न शक्यते। तदेव उच्यते दीर्घप्रवृत्त्युत्तरम् अन्तादिवद्भावप्रवृत्तावपि टाप् उत्पत्तिकालिक आनन्तर्य विघातस्य तेन वारयितुम् अशक्यत्वात्। केन वारयितुं? पूर्वान्तवद्भावेन वारयितुम् अशक्यत्वात्। अतः इदानीं टापः व्यवधानं तु भवति, तन्निवारयितुं सन्निपातपरिभाषाया अष्टाभाष्यकारेण तेन सह विरोधः नास्ति। अशास्त्रीयत्वात् सन्निपातस्य अन्तवद्भावेन अतिदेष्टुम् अशक्यत्वात्। किञ्च सन्निपातः यः सः अशास्त्रीयः, शास्त्रेण किमपि द्वयोः सम्बन्धविषये शास्त्रेण किमपि न उच्यते, तद् नियमयति यत् द्वयोः सम्बन्धस्य विघातकः न भवति इति। अतः अन्तादिवच्च इति शास्त्रीयं यद्विधानम् अशास्त्रीयकार्यस्य सहायकं न भवति, अशास्त्रीयकार्यस्य सहायकं न भवति। अतः इदानीम् अदन्तत्वं नास्ति, टापः व्यवधानं तु अस्ति एव। तन्निवारयितुं सन्निपातपरिभाषया यः प्रयासः भाष्यकारेण कृतः तेन सह अस्माकं विरोधः नास्ति। अत्र आवन्तात्तु इति तुना अरुचिर्बोधिता। तर्हि एतावता आवन्तात् तीसि इत्यनयोः सम्भवः प्रदर्शितः। अगङ्गात् अगङ्गाः इत्यादौ पूर्वान्तवद्भावेन आवन्तात् तिस्योः सम्भवः प्रदर्शितः। तत्र आवन्तात् तु इति मूले उक्तं। तु इत्यनेन अरुचिः नाम यथा कथञ्चित् तत्र प्रदर्श्यते चेदपि तत्र शास्त्रकाराणां तथा रुचिः नास्ति। तर्हि इदानीं भाष्यकारस्य शपाव्यवधानम् अस्ति एव। शपाव्यवधानम् अस्ति एव। एवमेवं पूर्वादत्वेन शपाव्यवधानम् अस्ति एव। भाष्यकाराणां मते किम् अस्ति? टापा व्यवधानं वारितं सन्निपातपरिभाषया। टापा व्यवधानं भवति, अतः सन्निपातपरिभाषया टाप् न भवति इति वारितं। इदानीम् अगङ्गात् इत्यत्र शब् न भवति इति वक्तुं न शक्यते। तेन भाष्येण विरोधः नास्ति अस्य, तेन भाष्येण विरोधः नास्ति। पूर्वान्तवद्भावेन यत् आवन्तत्वं भवद्भिः आपाद्यते, एवञ्च आवन्तात् परं तिस्योः यः सम्भवः भवद्भिः प्रदर्श्यते, तेन सह अस्य भाष्यस्य विरोधः नास्ति। तेन तथा चेत् शपः असम्भवः एव स्यात्, यथा टापः असम्भवः सन्निपातपरिभाषया वारितः, तदा शपः असम्भवः स्यात्। भाष्येण विरोधः तथा पक्षस्वीकारे अन्तादिवद्भावस्वीकारे भाष्येण विरोधः स्यात् वा इति या आशंका कृता, सा आशंका इदानीं निवारिता खलु। न इदानीं द्वयोः सम्बन्धं कल्पयितुं सन्निपातः नाम द्वयोः सम्बन्धः, तत्तु किमपि केनापि शास्त्रेण उक्तं वा? तत्तु केनापि शास्त्रेण न उक्तं। तद् अन्तादिवच्च इत्यनेन तादृशं प्रतिपादयितुं न शक्यते, द्वयोः सम्बन्धं प्रतिपादयितुं न शक्यते। अन्तादिवद्भावं पूर्वान्तवद्भावं कृत्वा द्वयोः सम्बन्धं कल्पयितुं न शक्यते खलु। एवमेव
एवं च अत्र आवन्तात् तु तुना अरुचिर्बोधिता आवन्तात् तिस्योः यः सम्भवः प्रदर्शितः तत्रापि मनोरमाकारस्य अरुचिरेव अस्ति किमर्थम् इत्युक्ते भवतामाशयः पञ्चमी समासाश्रयणे पञ्चमी तत्र पूर्वविधौ इत्यत्र स्थानियोद्भावः न भवति इति उक्तं खलु किमर्थं न भवति पूर्वविधिः नास्ति इति कृत्वा न भवति इति परन्तु पूर्वविधौ इत्यत्र यदि पञ्चमी पक्षः अङ्गीक्रियते पूर्वस्मात् विधौ इति यदा भवति तर्हि परकार्यं तु अस्ति एव अत्र खलु तस इत्यनयोः लोपरूपकं कार्यं तु अस्ति एव तद्दृष्ट्या तु स्थानियोद्भावः अवश्यं भवत्येव शपाव्यवधानं भवत्येव आवन्तात् तिस्योः सम्भवः नास्ति अवगतम् इदानीं तदेव आवन्तात् तिस्योः सम्भवः प्रदर्श्यते मनोरमाकारेण किमुच्यते आवन्तात् परं तिस्योः सम्भवः प्रदर्शितः अगङ्गात् अगङ्गा इत्यादिषु सम्भवः प्रदर्शितः तत्र शपाव्यवधानमस्ति खलु आवन्तात् साक्षात् परं तकारः नास्ति आवन्तात् साक्षात् परं स्य नास्ति खलु शपाव्यवधानमस्ति खलु इति चेत् पूर्वान्तवद्भावेन अस्ति इति उक्तम् ननु शपः स्थानिवद्भावेन पुनः शपः स्थानिवद्भावो भवति अतः शपः व्यवधानं भवति इति उक्तं खलु तदानीं किम् उच्यते शपः व्यवधानं न भवति स्थानिवद्भावः अत्र न भवति किमर्थं न भवति अपूर्वविधौ पूर्वविधिः नास्ति इति कृत्वा स्थानिवद्भावः न भवति शपा व्यवधानं न भवति आवन्तात् तिस्योः सम्भवः भवति इति तत्र उक्तम् आवन्तात् तु इति उक्तं तु इति कथनात् तथा इत्युक्ते यथा कथञ्चित् प्रतिपाद्यते आवन्तात् परं तिस्योः सम्भवः यथा कथञ्चित् प्रतिपाद्यते तस्य निवारणम् इदानीं क्रियते वस्तुतस्तु पञ्चमी पक्ष आश्रयणेन पूर्वविधौ इत्यत्र पञ्चमी पक्षं यदा आश्रयामः तदानीं तु स्थानियोद्भावः भवति यदि भवति तर्हि शपाव्यवधानम् अस्ति यदि शपाव्यवधानम् अस्ति तर्हि आवन्तात् परं तिस्योः सम्भवोऽपि नास्ति अतः तिस्योः सम्भवं प्रदर्शयितुम् आवन्तात् तु इति यदुक्तं तत्र मनोरमाकारस्यापि अरुचिर्विद्यते अवगतम् पंचमी समासाश्रयणे स्थानियोद्भावो अस्ति अस्य विधाने च न दृढमानम् अस्य अभिधाने च दृढम् अस्य अभिधाने च न दृढं मानं किञ्च तिस्योः सम्भवः कथं प्रतिपाद्यते भवति कुत्र प्रतिपाद्यते अगङ्गात् अङ्गात् वस्तुतः तादृशप्रयोगस्य अभिधाने एव दृढं मानं नास्ति अतः तादृशं प्रयोगम् आश्रित्य अत्र सम्भवः अस्ति इति तु वक्तव्यस्य आवश्यकता नास्ति अतः प्राचीनैः यदुक्तं किमुक्तम् असम्भवः इति ज्ञापोः विशेषणं तिस्योः न भवति तिस्योः इत्यस्य विशेषणं न भवति किमर्थमित्युक्ते असम्भवः इति यदुक्तं तत् समीचीनमेव यतोहि सम्भवः क्वापि न यत्र सम्भवः भवद्भिः प्रदर्शितः कुत्र अगङ्गात् अगङ्गात् तादृशस्य प्रयोगस्य अनभिधानम् अभिधाने दृढं मानं प्रमाणं किमपि नास्ति समापयामः किञ्चित् आवन्तेभ्यः आचार क्विब एव नास्ति आतो धातोः इति सूत्रस्थ भाष्य प्रामाण्यात् तत्र वार्तिककृता आतो अनाफः इत्युक्तम् इति तद्बीजम् क्षणमेव समापयामः गच्छन्ति परावर्तते तदेव अयं घट्टः समाप्यते अतः आवन्तेभ्यः इदानीं किमुच्यते तर्हि आवन्तात् तिस्योः सम्भवः प्रदर्शयितुम् आरब्धः इदानीं सोऽपि सम्भवः नास्ति कैश्चित् तावत् ण्यन्तादपि तिस्योः सम्भवः प्रदर्श्यते कैश्चित् ण्यन्तादपि तिस्योः सम्भवः प्रदर्श्यते कथम् इति चेत् किम् उदाहरणं तत्र अस्ति किमपि उदाहरणम् अस्ति तत्र नास्ति परन्तु अत्र शब्दरत्न मूलेन तद् नास्ति इति उक्तम् अत्र कैश्चित्
प्रतिपाद्यते तदपि नास्ति, तत्तु वस्तुतः नास्ति। कथं प्रयासः तैः कृतः नास्ति। कस्य स्त्री की हाँ की अचेकेत् इति रूपं सिद्ध्यते। कस्य स्त्री की, कस्य स्त्री की इत्यस्मात् की इति आचारार्थे क्विट् प्रत्यये कृते, की शब्दात् आचारार्थे क्विट् प्रत्यये कृते इदानीं धातुत्वम् अस्ति तस्य। यदि धातुत्वम् अस्ति चेत् लङ्लकारे तावत् तथैव श्लो इति द्वित्वम् इत्यादिकं भूत्वा अचेके पुनः अहं प्रक्रियां न वदामि यतोहि तद् तादृशं पदमेव नास्ति, केवलं प्रदर्शयितुम् उपायः तैः आश्रितः। की शब्दा कस्य स्त्री की इत्यर्थे ततः परं क्विप् तस्य धातुत्वात् अडागमात् इत्यादिकं भवति, श्लो इति द्वित्वं भवति, अचेके भवति, अचेके इदानीम् इकार अचेके इत्यत्र एकारः अस्ति, अचेके इत्यत्र एकारः अस्ति। अचेके अत्र के इत्यत्र कित्वम् इत्वं तु अस्ति, ङन्तत्वं तु अस्ति एव, अतः अचेके तत्र इकारस्य प्रायशः गुणः खलु। एवञ्च एकारे ङन्तत्वं तु अस्ति एव, ङन्तत्वम् अस्ति इत्यत्र ङन्तात् परं तकारः लभ्यते एव। की कस्य स्त्री की इति जातं खलु, की इति शब्दस्य क्विट् कृत्वा धातुं सम्पाद्य तस्य लङ्लकारे कृते अचेके इति जातं, गुणे इकारस्य गुणे कृते के इति जातम्। इदानीम् एकारे ङन्तत्वं तु अस्ति एव खलु, किन्तु ङन्तात् परं तकारः लब्धः खलु, लब्धः न वा? अतः तदेव तदपि ईकाररूपत्वं नास्ति इति सिद्धान्तः आदौ ज्ञातः इति कृत्वा तथा वदति। ईकाररूपत्वं नास्ति, अतः तदपि प्रतिपादयति शास्त्रकारेण। ईकाररूपेण नास्ति, अतः तद् प्रतिपादयति। सम्भवः कैश्चित् प्रदर्शितः, ङन्तादपि तिस्योः सम्भवः इति प्रतिपादयितुम् अयं प्रक्रमः। एवञ्च अचेकेत् इत्यादिषु ङन्तात् ति इत्यस्य सम्भवः अस्ति खलु इति चेत् आबन्तेभ्य आचारक्विवेव नास्ति। वस्तुतः आबन्तेभ्यः अगङ्गात् विषये इदानीं अग्रे तद्वत् आबन्तेभ्य आचारक्विवेव, अगङ्गात् इत्यादिषु यः सम्भवः भवद्भिः प्रदर्शितः, कः सम्भवः? गङ्गा शब्दस्य क्विट् कृत्वा पुनः तस्य धातुत्वं सम्पाद्य यः सम्भवः भवद्भिः प्रदर्शितः, वस्तुतः आबन्तात् क्विप् नास्ति एव। तर्हि यदि क्विप् नास्ति तर्हि अगङ्गात् इति पदमेव न निष्पद्यते। अतः सम्भवः कथं प्रदर्श्यते? सम्भवः नास्ति इति तु एतावता आगतं, परन्तु यः सम्भवः भवद्भिः प्रदर्श्यते वस्तुतः आबन्तात् आचारार्थे क्विवेव न भवति। तत्र भाष्यं प्रमाणं कथम् इति चेत् आबन्तेभ्य आचारक्विवेव नास्ति, आतो धातो इति सूत्रस्थ भाष्य प्रामाण्य। तत्र वार्तिककृता आतो अनापः इत्युक्तं तद्वि। तत्र आतो धातोः इति सूत्रेण किम् उच्यते? आकारान्त धातोः आकार लोपः विधीयते। तत्र आबन्तेभ्यः आकारस्य लोपं निवारयितुम् आतो अनापः इति वार्तिकम् आरब्धम्। आबन्तात् परस्य आकारस्य लोपः न भवति इति वार्तिकम् आरब्धम्, आतो अनापः इति। तत्र भाष्यकारेण उच्यते आबन्तात् क्विवेव न भवति चेत्, आबन्तात् क्विवेव न भवति चेत् आबन्त धातु एव न लभ्यते खलु, तर्हि लोपो न भवति इति वक्तुं का आवश्यकता? आबन्तात् धातोः आकारस्य लोपो मा भूत् इत्येतदर्थं वार्तिकम् आरब्धम्। किं वार्तिकम्? आतो अनापः, आतो न आपः, है ना, अनापः, आतो न आपः, आबन्तेभ्यः आकारस्य लोपो मा भूत् इत्येतदर्थं वार्तिकम् आरब्धम्। इदानीं भाष्यकारेण उच्यते
आचारार्थे आवन्तेभ्य धातुभ्य क्विबेव न भवति। यदि क्विब न भवति तर्हि आकारान्त धातुत्वमेव न सम्पद्यते, आवन्तत्व धातुत्वमेव न सम्पद्यते। यदि न सम्पद्यते तर्हि वार्तिकस्य आवश्यकता विद्यते वा? न विद्यते। अतः तथा वार्तिकं प्रत्याख्यातम्। अतः तेन भाष्येण ज्ञायते आवन्तात् परः क्विबेव न भवति। अतः अगङ्गादित्यादि उदाहरणानि भवितुं नार्हन्ति। तत्र आतो धातु इति सूत्रस्थ भाष्य प्रामाण्य तत्र वार्तिककृता आतो अनापः इत्युक्तमिति तद्बीजम्। आचार क्विबन्तात् यङ्लुक् तु नास्त्येव। अचेकेत् यङ् यङ् अचेकेत् इति यङ् तदेव, अन्यथा कथं तदागतम्? तदेव संयोगो भवति। तद् लङ्लकारस्य रूपं नास्ति, श्लो इति नास्ति। अचेकेत् इति वस्तुतः तत् पदमेव न कथं यथा कथञ्चित् एतैः प्रतिपाद्यते। अचेकेत् इति ण्यन्तादपि तिस्योः सम्भवः अस्ति, ण्यन्तादपि तिस्योः सम्भवः अस्ति इति प्रतिपादितुम् एतत् अत्र उपक्रान्तम्। तत्र अचेकेत् इत्यादिषु तदेव यङ् भवति, यङ्लुक् भवति, अनन्तरं तदेव द्वित्वम् इत्यादिकं भवति। तत्र ण्यन्तात् परं तिस्योः सम्भवः अस्ति खलु इति चेत् आचारक्विबन्तात् यङ्लुक् तु नास्ति। आचारक्विबन्तात् यङ्लुक् प्रयोग एव नास्ति। अतः अचेकेत् इत्यादि प्रयोगं प्रदर्श्य ण्यन्तात् तिस्योः सम्भवः अस्ति इति वक्तुं न शक्यते। तेन कस्य स्त्री की शब्दात् आचार क्विबन्तेभ्यो यङ्लुकि लङि अचेकेत् इत्यादो ण्यन्तादपि सम्भवः इत्यपास्तं। कैश्चित् यत् प्रतिपादितं ण्यन्तात् तिस्योः सम्भवः अस्ति इति, आचार क्विबन्तात् यङ्लुकः सम्भव एव नास्ति इति कृत्वा तादृशं पदमेव न निष्पद्यते। तदानीं तिस्योः सम्भवः इति वक्तुं न शक्यते। ईकार रूप अभावाच्च, ईकार रूप अभावात् अचेकेत् इत्यादौ ईकार रूप अभावाच्च, ईकार रूपेण तत्र ङी नास्ति इति कृत्वा तत्रापि तादृशं पदमेव न भवति इति। एतावता तर्हि किम् आगतं? सिद्धान्तः कः आगतः? किम् आवश्यकम्? ज्ञापोः विशेषणं सु एव, ति नास्ति। तत्र किं प्रमाणं? भाष्यकारस्य वचनं प्रमाणम्। असम्भवश्च प्राचीनैः तिस्योः सम्भवः नास्ति तदपि इदानीम् एतावता प्रमाणम्।